अजन्मानो लोका किमवयवन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिर्नादृत्य भवति अनीशो वा कुर्याद् भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवर संसेरत इमे। हे अमरवर इति संबोधनम्। अमराः देवाः। अमर वर अर्थात अमरेषु वरश्रेष्ठः तादृशः हे शिवः। सर्वेषु देवेषु श्रेष्ठः कः तर्हि शिवः एव। अवयवन्तोऽपि जगत् अजन्मा लोकाः वस्तुतस्तु सावयवयुक्ताः लोकाः पृथ्व्यादि भूर्भुवस्वः जनतप सत्यलोकादि जन्महीनाः जन्मरहिताः कथं भविष्यन्ति। ते सर्वेपि लोकाः सा अवयवयुक्ताः लोकाः सन्ति। अधिष्ठातारं किम् तर्हि एतेषां संपूर्ण ब्रह्माण्डस्य अधिष्ठारम् अपेक्षते एव। कोऽपि कर्ता अपेक्षते एव। भवविधिर्नादृत्य भवति। भवविधिः अर्थात सृष्टेः रचना। भव इत्यस्य अर्थः सृष्टिः, विधिः अर्थात रचना, सृष्टेः उत्पत्तिः। अनादृत्य भवति अर्थात अपेक्षारहितत्वात् इदं संपूर्ण ब्रह्माण्डं वा चतुर्दश भुवनं वा सर्वे लोकाः समुत्पन्नाः। अपेक्षारहितत्वात् एते लोकाः न समुत्पन्नाः। एवं अवयववन्तः अपि लोकाः अजन्माः कथं। तस्य कोऽपि कर्ता स्यादेव। अधिष्ठाता अधिष्ठातारम् अपेक्षितमेव। तर्हि केन चतुर्दश भुवनानि विरचितानि। अर्थात भगवान् शिवेनैव स्वकीय सामर्थ्येन स्वकीय ऐश्वर्येण एतानि चतुर्दश भुवनानि वा सर्वेपि लोकाः तेनैव रचिताः सन्ति। अनीशो वा कुर्यात् भुवनजनने कः परिकरः। पुनः अत्र शंका क्रियते। अथवा इदं जगत् इमानि चतुर्दश भुवनानि भगवान् शिवेन न रचितानि, किन्तु अनीशः केनापि जीवेन इमानि भुवनानि रचितानि, चतुर्दश भुवनानि रचितानि चेत् तर्हि भुवनजनने कः परिकरः तस्य सविधे
चतुर्दश भुवन रचनाकरणे कानि कानि साधनानि सन्ति तस्य सविधे। अर्थात न कस्यापि जीवेन इदं संपूर्ण चतुर्दश इदं संपूर्ण जगत न रचितं। चतुर्दश भुवनानि न रचितानि। लोकाः समस्ताः केनापि अनिशेन न रचितानि। लोकाः न रचिताः, किन्तु भगवान् शिवेनैव रचिताः सन्ति। किन्तु ये मंदाः मंदबुद्धियुक्ताः त्वां प्रति यतः यस्मात् कारणात् संसेरत इमे मंदाः त्वां प्रति संसेरत, अर्थात त्वां प्रति मंदबुद्धियुक्ताः जनाः तदा सर्वदा शंकां कुर्वन्ति। त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीणां वैचित्र्याद् दृजुकुटिलनानापथजुषां नृणामेको गम्यः त्वमसि पयसा मर्णव इव। अधुना खण्डनं कृत्वा अस्य श्लोकस्य आरम्भः क्रियते। भगवान् शिवः एव सर्वेषां मार्गाणां सर्वेषां मतानां गमनीयस्थानम् अस्ति इति प्रदर्शयति पुष्पदन्तः। पुष्पदन्तः कथयति, हे अमरवर, बहवः पन्थानः सन्ति, नानापथाः सन्ति। केचन ऋजवः पन्थानः, केचन कुटिलाश्च पन्थानः सन्ति। पथजुषां जुषन्ते भजन्ते, ते सर्वे भिन्न भिन्न मार्गेण सर्वे गच्छन्ति, सर्वे भजन्ति। त्रयी अर्थात वेद त्रयी, वैदिक मार्गः केचन भजन्ति, सांख्य मार्ग केचन गच्छन्ति, योग मार्गे पशुपति मते वैष्णव मते भिन्न भिन्न मार्गेण जनाः गच्छन्ति। केचन मार्गाः कुटिलाः, केचन मार्गाः ऋजवः सन्ति। प्रभिन्ने प्रस्थाने परमिद पथ्यमिति च, भिन्नाः भिन्नाः मार्गाः सन्ति, किन्तु अधुना पथ्यमिति च, मदः पथ्यमिति च, कः पथः श्रेष्ठः? तर्हि अत्र ये मंदाः सन्ति पुनः पुनः भवतां विषये शङ्कां कुर्वन्ति, तेभ्यः सर्वेभ्यः पुष्पदन्तः निवेद्यते यत् नृणामेको गम्यः पयसि मर्णव इव रुचीणां वैचित्र्यात्। अधुना मानवानां सर्वेषां रुचि तु वैचित्री वर्तते। केचन तुण्डे तुण्डे मतिर्भिन्ना
कुंडे कुंडे लवंपयः तुंडे तुंडे मतिर्भिन्ना केचन जनाः वेदमार्गेण गच्छन्ति केचन जनाः सांख्यमार्गेण गच्छन्ति केचन जनाः योगमार्गेण गच्छन्ति केचन जनाः पशुपत् मार्गेण गच्छन्ति केचन जनाः वैष्णवमार्गेण गच्छन्ति अनेन प्रकारेण कारणं किं किमर्थं ते भिन्न भिन्न मार्गेण गच्छन्ति तेषां सर्वेषां लक्ष्यं तु भगवत्प्राप्तिरेव अस्ति किन्तु भिन्न भिन्न मार्गेण रुचिकुटिलमार्गेण गच्छन्ति कारणं किं रुचीणां वैचित्र्यात् एतेषां सर्वेषां रुचिः तु भिन्ना भिन्ना विचित्ररूपा अत एव केचन जनाः कुटिलमार्गे गच्छन्ति केचन जनाः ऋजुमार्गेण गच्छन्ति किन्तु अत्र एकं सुन्दरं दृष्टान्तं पुष्पदन्तः यच्छति नृणाम् एको गम्यः भवतु नाम वेदमार्गेण गच्छन्तु सांख्ययोगमार्गेण गच्छन्तु पशुपत् वैष्णव जैन बौद्धादिमार्गेण जनाः गच्छन्तु किन्तु तेषां सर्वेषां जनानां गम्य एको गम्यः एकस्मिन् स्थले एव ते सर्वे गन्तुकामाः सन्ति अर्थात् तमसि पयसा मरणवैव यथा भिन्न भिन्न मार्गेण नद्यः वहन्ति गंगा यमुना सरस्वती नर्मदा इत्यादि याः नद्यः सन्ति ताः सर्वाः नद्यः भिन्न भिन्न मार्गेण ते वहन्ति गच्छन्ति किन्तु तासां सर्वासां नदीनां गम्यस्थानं तु समुद्रः एव लक्ष्यं तु समुद्रस्य प्राप्तिरेव तेनैव प्रकारेण एते सर्वे जनाः भिन्न भिन्न मार्गेण गच्छन्ति केचन वैष्णव वेद पशुपत् वैष्णव जैन बौद्धादि मार्गेण ये जनाः गच्छन्ति तेषां सर्वेषाम् एकमेव स्थानमस्ति गन्तव्यस्थानमस्ति तत्स्थानं किमस्ति तर्हि त्वम् एव असि हे शिव त्वम् एव असि यथा पयसा अर्णव इव ते सर्वेपि कुत्र समागमिष्यन्ति तर्हि भवतां चरणकमले एव ते सर्वे जनाः आगमिष्यन्ति महोक्ष खट्वाङ्गं परशुरजिनं भस्मपाणिनः कपालं चेतीयत् तव वरदतन्त्रोपकरणं सुरास्तां तां वृद्धिं ददति तु भवद्भ्रुप्रणयितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। अधुना भगवता शिवस्य अर्वाचीन स्वरूपं कीदृशमस्ति इति प्रदर्श्यते। तर्हि भगवतः शिवस्य सविधे किमस्ति 14 भुवनानि तेन विरचितानि सन्ति। 14 भुवन रचनाकरणे कानि कानि साधनानि तेषां सविधे शिवस्य सविधे अस्ति इति तस्मिन् श्लोके प्रतिपादितमस्ति। हे वरद इति संबोधनं
तर्हि प्रथमं प्रागेव महोक्षः भगवतः शिवस्य सविधे वृद्धवृषभः महानुक्षा महोक्षा मोक्षा एकः वृद्धः वृषभः वर्तते। खट्वायाः एकम् अङ्गम् अस्ति, खट्वाङ्गम्। तदनन्तरं परशु त्रिशूलमस्ति, अजिनमस्ति, भस्म वर्तते, फणिनः अर्थात् सर्पः वर्तते। अनेन प्रकारेण एता कपालमपि अस्ति। हे वरद चेत् एतत् तव तंत्रोपकरणं। हे भगवान शिवः, तव सविधे तंत्रोपकरणम् अर्थात उपकरणानि कानि? तर्हि एतादृशानि एव उपकरणानि सन्ति, साधनानि सन्ति। अनेनैव साधनेन, अनेनैव उपकरणेन सुरास्तां तां वृद्धिं ददति भवद्भ्रुप्रणहितां तु। भवतां सविधे सुराः देवाः आगमिष्यन्ति, तेभ्यः सर्वेभ्यः देवेभ्यः समृद्धिं त्वम्, असुरेभ्यः समृद्धिं त्वं ददति यच्छति। केन प्रकारेण? भवद् भ्रूप्रणहितां, भ्रुभङ्गमात्रेणैव तेभ्यः सर्वेभ्यः असुरेभ्यः देवेभ्यः भक्तेभ्यः जनेभ्यः त्वं भ्रुभङ्गमात्रेणैव समृद्धिम् ऐश्वर्यं त्वं ददति यच्छति। निश्चयेन हि नहि निश्चयेन आत्मारामं विषयमृगतृष्णां न भ्रमयति। ये आत्मारामाः सन्ति, ये आत्मनि ये रमन्ति, ये शिवतत्त्वे ये रमन्ति, ते निश्चयेन विषयमृगतृष्णायां ते कदापि न भ्रमन्ति। अर्थात विषय मृगतृष्णा अस्ति, तादृशी तृष्णा ये भवतां भक्ताः ये सन्ति, भवद्गुणगानं ये कुर्वन्ति, ते सर्वे विषय मृगतृष्णायां न भ्रमन्ति इति। ध्रुवं कश्चित् सर्वं सकलमपरस्त्वद्ध्रुवमिदं परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवञ्जिर्हेमि त्वां न खलु ननु दृष्टा मुखरता। अधुना स्तुति भवतां कीदृशी वर्तते इति अस्मिन् श्लोके प्रतिपाद्यते। पुष्पदन्तः हे पुरमथन इति संबोधनं कथयति। ध्रुवं कश्चित् सर्वं सकलम् अपरः त्वत् अध्रुवम् इदं जगत्। अर्थात कथनस्य तात्पर्यमस्ति यत् ये पतंजलि योग सांख्य योग मतानुसारिणः ये जनाः सन्ति, ते इदं जगत् ध्रुवम् अस्ति इति ते
आभणन्ति। किन्तु अन्ये बुद्धादि मतावलम्बिनः ये सन्ति ते कथयन्ति इदं जगत् अध्रुवं क्षणिकमस्ति। अपरः द्रव्याद्रव्ये अपरमतं क्षणिकमस्ति, ध्रुवमस्ति, अध्रुवमपि अस्ति इति जगत् प्रतिपाद्यते। अधुना व्यस्तविषये तादृशी भिन्न भिन्न स्तुति भिन्नं भिन्नं मतं तादृशम् अहं समस्ते अपि अस्मिन् स्तुत्यां विस्मितो अहम् अस्मि। विस्मित इव अहं सर्वं विलोकयामि। सर्वाः स्तुत्यः विलोकयामि, सर्वाः स्तुत्यः अहं विलोकयामि, एवं सर्वं मतम् अपि अहं विलोक्य अस्मिन् समस्ते अस्मिन् मतमतान्तरे विस्मित इव अहं विस्मितो अस्मि। किन्तु तथापि न स्त्वञ्जिर्हेमि भवतु नाम ये भिन्न भिन्न मतानुयायिनः ये वदन्ति ते वदन्तु नाम, किन्तु अहं तु भवतां स्तुति अवश्यमेव करिष्यामि। भवतां स्तुतौ अहं न जिर्हेमि, अर्थात अहं लज्जायुक्तो नैव भविष्यामि। अहं तु भवतां स्तुतिं करिष्याम्येव। दृष्टा न खलु निश्चयेन, ननु निश्चयेन दृष्टा मुखरता लज्जा न लज्जा यदि त्यक्ताश्चेत् तदा एव मम मुखरता आगमिष्यति, तदा एव अहं तव स्तुतिं कर्तुं समर्थो भविष्यामि। यदि मया लज्जा रिया धार्यते चेत् अहं तव स्तुतिं नैव करिष्यामि। अत एव मम तव स्तुतिकरणे अहं न जिर्हेमि, लेशमपि अहं लज्जां नैव करिष्यामि, किन्तु मम अलज्जो भूत्वा मुखरतां प्रदर्शयामि स्तुत्याम्। अधिक निर्लज्जो भूत्वा तव स्तुतिम् अहं करिष्यामि। तवैश्वर्यं यत्नात् यदुपरि विरिञ्चो हरिरधः परिच्छेतुं याता वनलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयत् स्वयं तस्थे ताभ्यां तव किमनुवृत्तिर्न फलति। अधुना अस्मिन् श्लोके एका शिवपुराणे कथापि आयाति। भगवतः शिवस्य ईदृशं माहात्म्यं कश्रेष्ठः इति ब्रह्मा विष्णोः मध्ये कलह सञ्जातः मध्ये यदीप्यमानः एकः स्तम्भः प्रकटितः। तवैश्वर्यं यत्तत्, तव ऐश्वर्यं कीदृशमस्ति। अनलमनलस्कन्धवपुषः, यदीप्यमान अनलवत् तेजस्वी ज्योतिर्लिंगस्वरूपं तव शरीरं तव ऐश्वर्यं कीदृशम् अस्ति इति
यत्नात् उपरि विरंचि अर्थात उपरि कः गतः तर्हि ब्रह्मा गतः, हरिः अधः एवं विष्णुः अधोभागे गतः, परिच्छेतुम् अवगन्तुं प्रयत्नेन अवगन्तुं तौ द्वौ अनलस्तम्भस्य आदि अन्तं परिच्छेतुं तौ द्वौ गतवन्तौ। कौ द्वौ तर्हि विष्णु ब्रह्माणौ। किंतु तथापि ततो भक्तिश्रद्धा बरगुणभ्यां गिरीश यत् हे गिरीश इति तु संबोधनम्। गिरिषु शयनं करोति इति गिरीशः, गिरीणाम् ईशा इति गिरीशः, हिमालयपर्वते पर्वतस्य यः ईश इति गिरीशः। त्वयोर्द्वयोर् ब्रह्मा विष्णोः भक्ति श्रद्धा बर गुरुभ्यां किमपि ऐश्वर्यं न प्राप्तं, किंतु भक्ति अर्थात वाचिकी सेवा भक्ति द्वारा कृता, कायिकी सेवा भक्ति द्वारा कृता, श्रद्धा मानसिकी सेवा कृता, गुरुगुणभ्याम अधिकाधिक ताभ्यां द्वाभ्यां भगवत शिवस्य सेवा कृता। अतएव सेवया त्वं प्रसन्नः स्वयं तस्थे अर्थात त्वं प्रकटितः। पूजा कृता, केन पूजा कृता तर्हि ताभ्यां द्वाभ्यां ब्रह्म विष्णुभ्यां पूजा द्वारा सेवा द्वारा भक्ति श्रद्धा द्वारा गृणद्भ्यां स्वयं तस्थे स्वयं त्वं प्रकटितो जातः। अर्थात दर्शनं स्वयमेव हे शिवः त्वया प्रदत्तः। किम तव अनुवृत्तिः सेवा किम न फलति? अनुवृत्तिः तव, अनुवृत्तिः नाम सेवा अर्थात ब्रह्मा विष्णोः सेवापि पूजा करणेन भक्ति श्रद्धा द्वारा गुरु भक्ति श्रद्धा द्वारा पूजा करणेन एव त्वं स्वयं तस्थे तेभ्यः दर्शनं त्वया प्रदत्तं। तर्हि सामान्यः मानवः पूजां करिष्यति चेत् तदा तु अवश्यमेव त्वं दर्शनं कारयिष्यति इति। अर्थात तव वृत्तिर्न फलति, तव सेवा कदापि किं न फलति, अर्थात फलति एव सर्वथा सर्वदा सर्वमेव कालेन फलति। यथा सेवा केन कृता तर्हि ब्रह्मणा सेवा कृता, विष्णु द्वारा सेवा संजाता, भक्ति श्रद्धा द्वारा ताभ्यां सेवा स्वीकृत्य स्वयमेव दर्शनं तेभ्यः प्रदत्तम्। अतएव सिद्धं भवति यत् तव वृत्तिर् किं न फलति, अर्थात वृत्तिर्न फलति अर्थात सेवा न फलति, अर्थात तव सेवा अवश्यमेव फलत्येव।
अयत्नादापाद्य स्त्रिभुवनमवेरभ्यतिकरं दशास्यो यद्बाहूनभृतरणकण्डूपरवसान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्ते स्त्रिपुरहरविस्फूर्जितमिदम्। स्थिरायाः त्वद्भक्ते हे त्रिपुरहर, हे त्रिपुरहर इति संबोधनम। हे शिवः विस्फुर्जितमिदम्। हे शिवः, हे त्रिपुरारी, हे त्रिपुर नाशकः शिवः, रावणस्य या भक्ति आसीत् तव चरणकमले कीदृशी भक्ति आसीत् तर्हि स्थिरा भक्ति आसीत्। सा भक्तेः एव प्रभावः विस्फुर्जितमिदम्, अर्थात प्रभावोऽयं कीदृशः। स्थिरायाः त्वच्चरणकमले रावणस्य या भक्तेः प्रभावः कीदृशः तर्हि अत्यन्तम् उन्नतं प्रभावोऽयं वर्तते। किं कृतं रावणेन तर्हि अयत्नादापाद्यस्त्रिभुवनमवैरभ्यतिकरम्। अनेन रावणेन त्रिभुवनं लोकत्रयम् अवैरं स्वबलेन कृतं, स्वभुजबलेन। अनेन रावणेन अयत्नात् आपाद्यः, यत्नं विना अनायासेनैव रावणेन भुवनत्रयम् अवैरयुक्तं कृतम्। एवं अनेन रावणेन दशासो यद्बाहु नभृतरणकण्डूपरवशान्। अस्य रावणस्य रणकण्डू न कुत्रापि शान्ता। कारणं कोऽपि शत्रु एव नास्ति। इन्द्रादि ये देवाः सन्ति तैः सर्वैः अस्य रावणस्य सामर्थ्यं बलं विलोक्य ते निराभिमानिनः संजाताः, वशीभूताः जाताः। रणकण्डू परवशान् वशीभूताः सर्वे कृताः केन रावणेन स्वबाहु बलद्वारा। अतएव न कोऽपि शत्रुः स्थितः, अतएव रणकण्डू न शान्ता जाता। पुनः किमर्थं त्वया तादृशं बलं 10,000 हस्ती बलं रावणेभ्यः त्वया प्रदत्तं हे शिव। तर्हि अनेन रावणेन स्थिरा भक्ति केन प्रकारेण प्रदर्शिता तर्हि शिरः पद्मश्रेणी रचितचरणाम्भो रुहबले। हे शिव, तव चरणकमले अनेन रावणेन स्वकीयम् एकं मस्तकं त्रोटयित्वा कर्तयित्वा
बलिरूपेण समर्पितं, पंक्तिरूपेण शिरांसि सर्वाणि तत्र स्थापितानि। अतएव तादृशीं भक्तिं, दृढ़ां भक्तिं विलोक्य त्वया रावणेभ्यः 10,000 हस्तिबलं तेभ्यः त्वया प्रदत्तम् इति। अमुष्य त्वत्सेवा समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वददिवसतौ विक्रमयतौ अलभ्या पाताले प्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीद् ध्रुवमुपचितो मुह्यति खल। हे त्रिपुरहर भगवान शिव, अमुष्य रावणस्य प्रतिष्ठा स्थितिः या आसीत् त्वयि अलसचलिताङ्गुष्ठशिरसि सति पाताले पि अलभ्य आसीत्। अर्थात किं जातम् अस्य रावणस्य भवद् अनुग्रहेण अनेन रावणेन बलं प्राप्तम्, अधुना दर्पः गर्वः समागतः। अतएव त्वत्सेवा समधिगत सारम, तत्सेवा करणार्थम सार रूपम यद बलम भुज वने आगतम बलम प्राप्तम। अतएव रावणेन तद्बलं प्राप्य तव कृपाबलं प्राप्य विचारितम अधुना अहम भगवान शिवस्य निवासस्थानं कैलासम अहम नेष्यामि लंकां प्रति इति विचिन्त्य बलात् हठात् त्वद् अधिवसतः अर्थात कैलासे समागत्य विक्रमयतः कैलासस्य उत्तोलनार्थम उद्युक्तः। भीता पार्वती उक्तं शंकरं प्रति तदा भवद्भिः किं कृतं? तदा केवलम् अलसचलिताङ्गुष्ठशिरसि मंदेन आलस्ययुक्तेन केवलं कैलासस्योपरि अंगुष्ठसञ्चालनमात्रेणैव अयं रावणः पाताले अलभ्य, पाताले गतः। केवलं मंद आलस्ययुक्त शिवस्य अंगुष्ठमात्र संचालनेनैव अस्य रावणस्य गतिः पाताले संजाता, पातालं प्रति गतोऽयं रावणः। प्रतिष्ठा त्वय्यासीद् ध्रुवमुपचितो मुह्यति खलः। तव सकाशात् अनेन यत् प्राप्तं तदेव ध्रुवं समृद्धयुक्तं बलं मया प्राप्तम् इति विचिन्त्य अयं खलः मुह्यति। रावणः दर्पयुक्तो जातः, खलयुक्तो जातः, मोहयुक्तो जातः। एवं अस्य रावणस्य गतिः केवलं कैलासपर्वतस्य मस्तके आलस्ययुक्तेन
अंगुष्ठसञ्चालनमात्रेणैव अस्य रावणस्य गतिः पाताले जाता इति। वृद्धिं सूत्राम्णो वरदपरमोच्चैरपि सति मदश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरि त्वच्चरणयोर्न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनति। अस्मिन् श्लोके उक्तमस्ति यत् हे शिवः कीदृशः बाणासुरः। बाणासुरः अपि भवतां भक्तः हे वरद इति संबोधनं। यद्रुद्रिं सूत्राम्णो, सूत्राम्णः इन्द्रः, यद् रुद्धिम् ऐश्वर्यं यदासीत्, कीदृशम् ऐश्वर्यम् आसीत्। परमोच्चै अपि सतीं, परम उच्च उन्नतम् ऐश्वर्यम् इन्द्रस्य आसीत्। किन्तु अनेन बाणेन किं कृतं। तव भक्तिद्वारा अधश्चक्रे परिजनविधेयस्त्रिभुवन, त्रिभुवने अनेन बाणेन एतादृशम् ऐश्वर्यं प्राप्तं यत् इन्द्रस्य ऐश्वर्यमपि न्यूनं जातम् इति। एतादृशम् ऐश्वर्यं तव भक्तिद्वारा त्वच्चरणयोर्वरिवसितरि, तव चरणे नमस्कारं कृत्वा अनेन बाणेन किं कृतं। तर्हि इन्द्रस्य ऐश्वर्यम् अपि न्यूनीकृतं। तत् न चित्रं, तच्चित्रं, तत्र आश्चर्यं नास्ति। कारणं किम्। अनेन बाणेन तव चरणयोर्वरिवसितरि, वरिवसितरि अर्थात् पुनः पुनः नमस्कारं कृत्वा बाणेन इन्द्रस्य सामर्थ्यम्, इन्द्रस्य ऐश्वर्यं न्यूनीकृतं। तत्र किमपि आश्चर्यं नास्ति। कारणम् अयं बाणासुरस्तु भवताम् एव भक्तः। अत एव उक्तमस्ति न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनतिः। त्वयि अर्थात त्वयि अवनतिः, शिरसि तव समीपे यः, तव चरणकमले यः शिरः नमति, किं तस्य उन्नतिर्न भवति। अर्थात तस्य उन्नति भवत्येव, न कस्याप्युन्नत्यै। कस्य उन्नतिर्न भवति। यः भवतां चरणकमले शिरः अवनति नमनं करोति, शिरसाष्टांगं प्रणामं यः करोति, तस्य अवश्यमेव उन्नतिर्भवत्येव। यथा बाणासुरेण पुनः पुनः नमस्कारं कृत्वा पुनः पुनः भक्तिं सेवां पूजां च कृत्वा इन्द्रस्य अधिकम् ऐश्वर्यम् अनेन प्राप्तम् इति भावः। अखण्ड ब्रह्माण्ड क्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविशंसंरतवत सकल्मासः
कंठे तव न कुरुते न श्रियमोहो विकारोऽपि श्लाघ्यो भुवन भयभङ्गाभ्यसनिनः। अत्र संबोधनमस्ति, हे त्रिनयन, हे शिव, त्वं कीदृशः तर्हि भुवन भयभङ्गव्यसनिनः। त्रिभुवने यदा आगच्छति भयं, तस्य भयस्य भङ्ग करण व्यसनयुक्तो त्वम् असि। भुवन भयभङ्ग व्यसनिनः, तादृशः त्वम् असि। संपूर्ण भुवने जगति भयम् आगच्छति चेत् शीघ्रमेव त्वं तस्य भयस्य भङ्गं करोसि। अर्थात समुद्रमन्थनं संजातं तस्मिन् अवसरे कालकूटं विषं निर्गतं। तस्मिन् समये किं जातं? तस्मिन् समये अकाण्ड ब्रह्मांड क्षयचकित देवासुरकृपा प्रलय संजातः। संपूर्ण ब्रह्मांड हलाहल विषेण ज्वलितम्। तस्मिन् अवसरे कालकूटं निर्गतम्। अतएव चकिताः देवाः असुराः। अधुना भवद्भिः किं कृतं? संव्रतवतः पीतवतस्तव कंठे यः कल्मासः कालिमा समागता। तस्मिन् समये विधेयस्य सिद्ध्य त्रिनयन विषं संव्रतवत। त्रिनयनम् इति तु भवतां संबोधनं। विधेयः संव्रतवतः, तस्य विषस्य पानं त्वया कृतं। तेन किं सञ्जातं? कल्माषः कंठे, विषपानेन गले कालिमा समागता। अतएव विकारः समागतः। गरलपानेन कंठे कालिमा आगता, किंतु कंठे श्रियं शोभां न कुरुते कालिमा, अर्थात अपितु कुरुते एव। गरलपानेन विषपानेन यद आगतं चिह्नं किंचित विकारः समागतः, सोपि विकारः श्रियं न धारयति, शोभां न धारयति, अर्थात शोभां धारयति एव। तादृशः भुवन भयभङ्ग व्यसनिनः त्वम् असि। हे भगवान् शिवः, तो स्वभावः एव तादृशः वर्तते यत् त्रिभुवने यत् किमपि भयादिकम् आगच्छति चेत् सर्वेपि चकिताः भवन्ति देवाः। तस्मिन् अवसरे त्वमेव भुवनस्योपरि आगतं भयं भङ्गकरणार्थं व्यसनं त्वमेव धारयसि इति। असिद्धार्था नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिखा सपश्यन्निषत्वां
इतरसुरसाधारणमभूत् स्मर स्मर्तव्यात्मा न हि वशिषुपथ्य परिभवः। अस्मिन् श्लोके कामदेवस्य दहनम् एवं कामदेवस्य बाणाः कीदृशाः सन्ति तत्सर्वं प्रतिपादितमस्ति। हे ईश इति संबोधनं यस्य कामदेवस्य बाणाः नैव असिद्धार्थाः, कदापि ते बाणाः पराभवयुक्ताः न भवन्ति। ते बाणाः सर्वथा देवासुर नरे विजययुक्ताः उत्कृष्टाः एव भवन्ति। अकृतकार्याः न निवर्तन्ते, अर्थात कार्यं कृत्वा एव ते बाणाः निवर्तन्ते। तादृशाः बाणाः सन्ति। जगति जैनो यस्य विशिखाः, यस्य कामदेवस्य बाणाः जगति जैनः, तादृशाः लोके भुवने संपूर्ण त्रिभुवने ते बाणा जैनः बाणाः सन्ति। एवं कार्यं कृत्वा एव ते निवर्तन्ते। कार्यं कृत्वा कदापि नागच्छन्ति, कार्यं सम्पाद्य कार्यं पूर्णं कृत्वा ते एव निवर्तन्ते। तादृशाः जगज्जैनः बाणाः सन्ति, अमोघ बाणाः सन्ति। कार्यं सम्पादितम् एव ते कुर्वन्ति। तादृशाः एव ये बाणाः सन्ति। कस्य? स्मरस्य अर्थात कामदेवस्य। कुत्रापि देवस्योपरि असुरस्योपरि नरस्योपरि यदा कामदेवः ते बाणाः क्षिपन्ति चेत् ते बाणाः असिद्धार्थाः नैव भवन्ति। अर्थात कार्यं कृत्वा एव ते आगच्छन्ति। तादृशाः बाणाः नित्यं जैनः ते बाणाः भवन्ति। एवं तादृशम् अतीव शौर्ययुक्तं पौरुषयुक्तम् अयं कामदेवः तादृशो वर्तते। इतरसुरसाधारणम् अभूत् सपश्यन्, स कामदेवः पश्यन्, कस्य? ईशत्वां, त्वां पश्यन्। कामदेवः विचारयति, विलोकयति यत् साधारणम् अभूत्। अयं भगवान् शंकरः इतरसुरसाधारण, अन्ये ये साधारण देवाः ये सन्ति, तादृशोऽयं शंकरः साधारण देवः इति विचिन्त्य इति पश्यन् अनेन किं कृतम्? अनेन भगवान् शिवस्योपरि स्वकीयबाणं क्षिप्तम्। तदा तस्य कामदेवस्य दशा कीदृशी संजाता? स्मर्तव्यात्मा। स्मरः कीदृशः संजातः? तो तर्हि स्मर्तव्यात्मा संजातः, अर्थात शरीररहितं कामदेवं जातम्। अर्थात भगवान् शंकरस्य नेत्रकमलात्
त्रिनेत्रात् निर्गता वह्नि सा वह्नि द्वारा अयम कामदेवः ज्वलितः भस्मीभूतो जातः। स्मर्तव्यात्मा संजातः अर्थात शरीर रहितो जातः। वशिषु वशिषु येषां सर्वाणि इंद्रियाणि वशीभूतानि सन्ति तादृशेषु भगवान् शिवस्योपरि यदि बाणाः क्षिप्ताः तर्हि पथ्यः परिभवः न हि वशिषु पथ्यः परिभवः। ये वर्तन्ते इंद्रिय वशीभूताः येषां सन्ति तादृशानां जनानाम् उपरि यदि क्रियते प्रहारः तर्हि पथ्यः न भवति अर्थात हितकारी न भवति। परिभवः कदापि कामदेव समर्थो न भवति। वशीभूतानां जनानां विषये यदि अवहेलनां कृत्वा अयं साधारणदेवः इति मत्वा अनेन क्षिप्तं बाणम् अतएव वशीभूतानां जनानाम् उपरि क्षिप्तं बाणं कदापि कामदेवस्य कल्याणकारकं न भवति। ये अर्थात कथनस्य तात्पर्यम् इदमस्ति यत् येषाम् इन्द्रियाणि वशीभूतानि सन्ति तेषाम् उपरि कामदेवानां बाणाः कामदेवस्य बाणाः कदापि फलीभूताः समर्थाः न भवन्ति। भगवान् शिवस्तु योगिराजः योग अतएव योगेश्वरः तादृशस्य भगवान् शङ्करस्योपरि क्षिप्तं बाणं कदापि कल्याणकारकं न भवति समर्थो न भवति। महीपादाघातात् व्रजति सहसा संशयपदं पदं विष्णोर्भ्राम्यत् भुजपरिगरुगणाग्रहगणं मूर्धोर्धौस्थं यात्यनिभृतजट्टाटाडितटटा जगद्रक्षायै त्वं नटसि ननु वामेव विभूता। श्लोकेस्मिन् जगद्रक्षणाकरणार्थं भगवान् शिवः कथं ताण्डवनृत्यं करोति इति वर्णितं श्रीपुष्पदन्तेन। वस्तुतस्तु भगवान् शिव ताण्डवं करोति ताण्डवनृत्यं करोति किमर्थमिति चेत् तर्हि जगद्रक्षाकरणार्थं जगद्रक्षायै त्वं नटसि हे ईश हे भगवान् शिव तव नृत्यं ताण्डवम् अतीव प्रसिद्धं मनोहरं च अस्ति किन्तु किमर्थं त्वं ताण्डवनृत्यं करोसि तर्हि जगद्रक्षायै इदं ताण्डवनृत्यं भवताम् अस्ति। एवं किन्तु पादविन्यासेन किं भवति तर्हि पादविन्यासेन ताण्डवसमये पादविन्यासेन पृथ्वी पादाघातेन पृथ्वी मही संशयपदं प्राप्नोति संशयुक्ता संजायते। एवं
पदम विष्णोर ब्राह्म्य भुजग परिगरुगण ग्रहगणम। तांडव नृत्य समय पदम विष्णोर अर्थात अंतरिक्षे तांडव समये ब्राह्म्य पुनः पुनः हस्त संचालनम भवतां भवति। परिगरुगण ग्रहगणम वर्तुलाकारेण परिघा सदृशम हस्तसञ्चालनं भवति। अतएव दृढं लम्बमानं तव हस्तसञ्चालनेनैव अन्तरिक्षेऽपि ये ग्रहगणाः सन्ति, यानि यानि नक्षत्राणि सन्ति, तानि सर्वाणि रुग्णत्वम् अनुभवन्ति। अर्थात ते ग्रहाः तानि नक्षत्राणि सर्वाणि अपि रुग्णत्वं प्राप्नोति। अर्थात ते ग्रहाः नक्षत्राणि अपि भीतानि भवन्ति। एवं मुहूर्तोत्स्थं यात्यनिवृत जटाताडितटा भवतां या जटा पुनः पुनः अंतरिक्षे स्वर्गे आघातत्वात् स्वर्गलोके जटायाः आघातो भवति। अतएव आघातेन किं भवति? ताडितटा जटायाः आघातेन स्वर्गलोकेऽपि सर्वे देवाः भयभीताः भवन्ति। एवं अनेन प्रकारेण जगद्रक्षायै त्वां नटसि ननु वामेव विभूता। त्वं तु किमर्थं तर्हि जगन्नाशाय तव ताण्डवनृत्यं नास्ति, किन्तु जगद्रक्षणार्थं तव ताण्डवनृत्यमस्ति। त्वं नटसि जगद्रक्षायै ननु वामेव विभूता। ये बलशालिनः जनाः सन्ति तेषां कार्यं सुष्ठु अस्ति चेत् तत्रापि संशयो भवति। अर्थात तथापि उपद्रवयुक्तं भवति। वस्तुस्तस्तु उपद्रवो नास्ति, किन्तु योग्यमस्ति, जगद्रक्षायै अस्ति, किन्तु तथापि विभूता यस्य शौर्यं यस्य बलं यस्य विभूता अस्ति तस्य कार्यं कदा कदाचित् संशयपदं भवति। यथा एकस्मिन् उदाहरणे प्रतिपादितं, कोऽपि राजा स्वसेनां नीत्वा निर्गच्छन्ति स्वराज्यात्। वस्तुतस्तु रक्षणार्थं ते गच्छन्ति, किन्तु तथापि सर्वे नगरजनाः भीताः भवन्ति, उपद्रवयुक्ताः ते भवन्ति। अधुना किं भविष्यन्ति? युद्धं भविष्यन्ति, अस्माकम् उपरि आक्रमणं भविष्यन्ति। अनेन प्रकारेण ते संशययुक्ताः भवन्ति। तथैव किन्तु राजा तु रक्षणार्थं गच्छन्ति, राजा तु रक्षणार्थं गच्छति, किन्तु तथापि जनाः लोकाः संशये ते पतन्ति। वियद्व्यापीतारा गणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्यः पृषतलघुदृष्टा शिरसि ते जगद्वीपाकारं जलदिवलयं तेन कृतमित्यनेन्नेवन्नेयं धृतमहिमदिव्यं तव वपुः हेष।
अधुना अस्मिन् श्लोके गङ्गायाः धारणम् उद्धरणं शिवेन कथं कृतम् इति प्रतिपाद्यते। हे ईश इति संबोधनं। हे शिव, वियद्व्यापी तारा गणगुणित फेनोद्गम रुचि। अर्थात इयं गंगा कीदृशी तर्हि नक्षत्रवृंदेन तारागणेन शुभ्रत्वादिगुण संपन्नेन फेनेन वर्धिता रुचि तादृशी इयं गंगा वियद्व्यापी संपूर्ण जगति व्याप्ता, आकाश व्याप्ता। वियद नाम आकाशम, आकाशे व्याप्ता आच्छादिता तादृशी इयं गंगा कीदृशी तर्हि नक्षत्रवृंदेन तारागणेन शुभ्रत्व गुण संजातेन वर्धितेन फेन चाचक्यमाना सा गंगा, फेन द्वारा चाचक्यमाना तादृशी गंगा वारां यस्य प्रवाहः तव शिरसि पृषत लघुदृष्ट बिंदुरपि लघुबिंदु अपि तादृशी गंगा संजाता तव शिरसि। एवं प्रवाहेण गंगायाः प्रवाहेण जलदिवलयं विक्रमयतः जगद्वीपाकारं जलदीनां वृंदं जगद् भूलोकं द्वीपाकारं जम्बूद्वीपादि सप्तरूपकम् अर्थात संपूर्ण जगत द्वीपाकारं संजातम्। भवतां मस्तके इयं गंगा बिंदुरूपेण आगता, तादृशी बृहती भवतां जटा, किन्तु प्रवाहः गंगायाः तेन संपूर्ण पृथ्वीं वलयीकृता अर्थात द्वीपीकृता तादृशी इयं गंगा। अनेन प्रकारेण त्वयेन्नेवन्नेयं धृतमहिम दिव्यं तव वपुः। अतएव अनेनैव एव उन्नेयम् अतीव उन्नतं तव महिमा त्वया धृतमस्ति, तादृशं धृत महिमा तव वपुः तव शरीरं दिव्यं तेजस्वी युक्तं तेजोयुक्तं तव शरीरम अस्ति। गंगा मस्तके शोभित शोभायुक्तं तव दिव्यं वपुः अस्ति।